ॐ श्री गणेशाय नमः। ॐ श्री सांब सदाशिवाय नमः। अथ रुद्रीपाठः। अथ षडङ्गन्यासः। हरिः ॐ मनोजूतृजुखतामाजस्य बृहस्पतिर्यज्ञमिमं तनोत्वरिष्टं यज्ञगुं समिमं दधातु विश्वे देवा स इह मादयन्तामों प्रतिष्ठ। ॐ हृदयाय नमः। ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम् जह्वा इव प्रवयामुज्जिहानाः प्रभानवः सिस्रते नाकमच्छ। ॐ शिरसे स्वाहा। ॐ मूर्धानं दिवो वरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगुं सम्राजमतिथिं जनानामासन्ना पात्रं जनयन्त देवाः। ॐ शिखये वसट। ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। ॐ कवचाय हुम। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात् सम्बाहुभ्यान्धमति सम्पतत्रैर्द्यावा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय वौषट। ॐ मानस्तोकेतनये मानयायुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट्। ध्यानम्। ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तातिस्तुतममरगणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। भगवते श्री हरेश्वर महादेवाय नमः। अथ रुद्राष्टाध्यायी पाठः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहम जानि गर्भधमा त्वं जासि गर्भधम् गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च छन्दाः सूचिभिः सम्यन्तु त्वा सह स्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदधे कुधीराः जदपूर्वं यक्ष्यमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजो गुंखि यस्मिन् प्रतिष्ठिता रथनाभा विवाराः यस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वा निवजन्मनुख्या नेनीयते भीषुभ्रिवार्जिन इव हृत्प्रतिष्ठं जदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु
हरिः ॐ सहस्रशेरेखा पुरुषः सहस्राक्ष्यः सहस्रपात् स भूमिगुं सर्वतः स्मृत्वा त्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्य सानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्ञायाश्च पुरुषः पादोष्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध उदैत्पुरुषः पादोषेहा भवत् पुनः ततो भिखुवं व्यक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यम् पशुस्ताश्चक्रे वायव्यान्नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचोभयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बरेः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुषं व्यदधुः कतिधाभ्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंसिष्णोर्द्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तो स्यासीदाज्यं ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानान् अवध्नन् पुरुषं पशुम् जदनेन जदनमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्यापहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनौ व्यात्तम् इष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण हरिः ॐ आसुः सिसानो ब्रखभो न भीमो घनाघनः शोभणस्य रेखणीनां संक्रन्दनो निमिख एकवीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेना निमिखेण जिष्णुना जुत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तसहध्वं युधो नर इकुहस्तेन वृष्णा स इकुहस्तैः सनिखङ्गिभिर्वसी स गुंसृष्टा सयुध इन्द्रो गणेन्न स गुंसृष्टजित्सोमपा बाहु सर्द्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथे न रक्षोहामित्रा अपबाधमानः प्रभञ्जत्सेनाः प्रमीळो युधा जयन्नस्माकमेद्य वितारथा नाम बलविज्ञायस्थवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित
गोत्रभिदङ्गो विदं वज्रबाहुञ्जयन्तमज्मप्रमिणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुंरवध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुष्यवनः प्रतनाखाड्डयुध्योऽस्माकगुंसेना अवतु प्रियोत्सो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुंसर्धौग्रह्म महामनशाम्भुवनच्यवानां घोघो देवानां जयतामुदस्तात् उद्धरेखयमघवन्नायुधानुसत्त्वनां मामकानां मनागुंसे उद्वृत्तहन्वाजिनान् वाजिनान्युद्रथानां जयतां जन्तुघोखाः अस्माकमिन्द्रः समृते खुध्वजे सस्माकं जा इखवस्ताज्जयन्तो अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाज्ञानप्वे परेहि अभिप्रेहि निर्दह हृत्सु शोकेरन्धेनामित्रास्तमसा सचन्ताम् अवसृष्टा परापत सर्वे ब्रह्म सगुंसिते गच्छान् मित्रान् प्रपद्य स्वमामीखा खञ्चनोचिखः प्रेता जयता नर इन्द्रो वः शर्म गच्छतु उग्रावः सन्तु बाहवो नाधृष्या जथा सथ असौजा सेना मरुतः परेषामभ्येतिन ओजसा स्पर्धमाना ताङ्गुहत तमसा पवृतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म गच्छतु विश्वाः शर्म गच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वा नुदेवा मदन्तु हरिः ओम बिभ्राट् बृहत् पिबतु सौम्यं मध्वायुर्ददज्ञपता वविहृतं वातजूतोजो अभिरक्षतित्मना प्रजाः पुपोखपुरुधा विराजति उद्युत्तञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकक्षसा भुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि देव्या वध्वर्जु आगतगुंरथेन सूर्यत्वचा मध्वा जज्ञगुं समञ्जाथे तं प्रज्ञथा यं वेनश्चित्रं देवानां तं प्रज्ञथा पूर्वथा विश्वथे मथा ज्येष्ठता तिम्बरिः खदगुं स्वर्विदम् प्रतीचीनं व्रजनन्दोहसे धुनिमा सुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत्कृष्णिगर्भा ज्योतिर्जरायुरजसो विमाने इममपागुं सङ्गमे सूर्यस्य शिशुन्न विप्रा मतिभीरिहन्ति चित्रं देवानाम् उदगादनीकञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्तुखश्च आन इडाभिर्विदथे कुसुषस्ति विश्वानरः सविता देव एतु अपि यथा जुवानो मत्स्यथानो विश्वं जगदभिपित्वे मनीखा जदद्दकच्चवृत्तहन्नुदगा अभिसूर्य सर्वन्तदिन्द्रते वसे तरणिरुष्यदरे सतो ज्योतिष्कृतसि सूर्य विश्वमाभासिरोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं सञ्जभार यद्देदयुक्तहरितः सदस्थादाद्रात्री वा सस्तनुते सिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुतेद्योरूपस्थे अनन्तमन्यद्रुसदस्य पाजः कृष्णमन्यद्धरितः संभरन्ति बडमहा असि सूर्यबडादित्यमहा असि महस्ते सतो महिमापनस्य ते धादेव महा असि वट्सूर्य सर्वसा महा असि सत्रादेव महा असि मनहा देवा नाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम् अद्या देवा उदिता सूर्यस्य निरगुं हसः पिप्रीता निरवद्यात्
तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतन्मर्तञ्च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन् हरिः ॐ ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यवौतोतैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरितृताङ्कुरुमाहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुंसुमनासत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिखक अहिश्च सर्वाञ्जम्भयः सर्वाश्च जातु धान्योद्धराचीः पराशुव असौजस्ताम्रो वरुण उत बभ्रोः सुमङ्गलः ये चैनगुंरुद्रा अवितो दिक्षु श्रिताः सहस्रशो वैखा गुंहेड ईमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपादृसन्नदृसन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्न्योर्जाम् जास्यते हस्तैखवः पराता भगवो वप विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तु विश्वतः अथौज इखुधिस्तवारे अस्मन्निधेहि तम् अवतत्य धनुष्ट्वगुं सहस्राक्षसते कुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्तयायुधाया नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मानौक्ष्यन्तमुत मानौक्षितं मानो वधिः पितरं मोत मातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकेतनये मानयायुखि मानो गोखुमानो अस्वेखुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्विखीमथे पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बबलुसाय व्याधिने नानां पतये नमो नमो भवष्यहेत्यै जगतां पतये नमो नमो रुद्रायाततायिने क्षेत्राणां पतये नमो नमः सूताया हन्त्यै वनानां पतये नमो नमो रोहितायस्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवष्कृतायोखधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोखाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निखङ्गिण इकुधिमते तस्कराणां पतये नमो नमः श्रिकायभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नमो उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आव्याधिनीभ्यो विविदन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो
ग्रत्सेभ्यो ग्रत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानीभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो वीडुष्टमाय चेखुमते च नमो हृष्वाय च वामनाय च नमो बृहते च बर्खीयसे च नमो वृद्ध्याय च सवृधे च नमो ज्ञाय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्र्याय च सीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भ्याय च नमो जगन्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः ऊर्वर्जाय च खल्याय च नमो वन्याय च कक्षाय च नमः सर्वाय च प्रतिसर्वाय च नमः आसुखेणाय च सुरथाय च नमः सूराय च वभेदिने च नमो विल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुधिमते च नमस्तीक्ष्णे सवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो विघ्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पारजाय च वारजाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः सस्फ्याय च फेन्याय च नमः सिकत्याय च प्रवाजाय च नमः किगुंसिलाय च क्षणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेख्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुष्क्याय च हरित्याय च नमः पागुंसभ्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरुमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमः ईखुकृद्भ्यो धनुष्कृद्भ्यश्च वो नमो नमो वह किरिकेभ्यो देवानांगुहृदयेभ्यो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिर्हतेभ्यः द्रापेऽन्दसस्पदे दरिद्रनीललोहित आसां प्रजानां येषां पशूनां मा भेर्माङ्रोन्मोचनः किञ्चनाममत इमा रुद्राय तवशे कपर्दिने क्षयद्वीराय प्रभरामहे मतिः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवातनोः शिवा विश्वाहा भेखजी शिवारुतस्य भेखजी तया नो मृडजीवसे परिनो रुद्रस्य हेतिर्वृणुक्तु परितेखस्य दुर्मतिरघायोः अवस्थिरामगवद्भ्यस्तनुखवीडवस्तोकायतन याय मृड वीडुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयो न्यमस्मिन्निवपन्तु ताः सहस्राणि सहस्रो बाह्वोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असंख्याता सहस्राणि जे रुद्रा अधिभूम्यां
तेखागुं सहस्रजोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवा अधि तेखागुं सहस्रजोजने वधन्वानि तन्मसि नीलग्रीवाः सितिकण्ठा दिवगुं रुद्रा उपसृताः तेखागुं सहस्रजोजने वधन्वानि तन्मसि नीलग्रीवाः सितिकण्ठाः सर्वा अधः क्षमाचराः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जे वृक्षे कुसस्पिञ्जरा नीलग्रीवा विलोहिताः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जे पथां पथि रक्षय ऐलवृदा आयुर्धः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति स्रकाहस्तानि खङ्गिणः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जेन्नेखु विदन्ति पात्रेखु पिबतो जनान्न तेखागुं सहस्रजोजने वधन्वानि तन्मसि जयेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेखागुं सहस्रजोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिविजेखाम्बरखमिखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिक्मोजश्च नो द्वेष्टितमेखाञ्जम्बे दध्मः नमोऽस्तु रुद्रेभ्यो जे अंतरिक्षे जे खां वातैखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिक्मोजश्च नो द्वेष्टितमेखाञ्जम्बे दध्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे खामन्नमिखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिक्मोजश्च नो द्वेष्टितमे खाञ्जम्बे दध्मः ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ वयगुं सोमव्रते तव मनस्तनोखु बिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्व स्वाहैखते रुद्रभागयाखुस्ते पशुः अवरुद्रमदीमहजवदेवं त्र्यम्बकं यथा नो वस्य संस्करद्यथानः श्रेयसस्करद्यथानो व्यवसाययात् भेखजमसि भेखजङ्गवे स्वाय पुरुखाय भेखजम् सुखं मेखाय मेष्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूजवतोतिः अवततधन्वा पिनाकावसः कृत्तिवासा अहिगुंसन्नः शिवोतिः त्रायुखञ्जमदग्नेः कश्यपस्य त्रायुखम् यद्देवे खुत्र्यायुखं तन्नो अस्तु त्रायुखं शिवो नामासि स्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ॐ उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सासह्वाश्चाभ्युगुवाच विक्षिपः स्वाहा अग्निगुं हृदये नासनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जक्ना सर्वमतश्नाभ्यामीशानमन्युना महादेवमन्तः परसव्येनोग्रं देवं वनिष्ठुना वसिष्ठहनुः सिंगिनिकोस्याभ्याम् उग्रं लोहितेन मित्रगुं सौर्वृत्तेन रुद्रं दौर्वृत्तेनेन्द्रं पक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठगुं रुद्रस्यान्तः पार्श्व्यमहादेवस्य जत्किच्छर्वस्य वनिष्ठुः पशुपतेः पुरी तत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्थभ्यः स्वाहा स्थभ्यः स्वाहा मजभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा
तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निष्कृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्याङ्गुं स्वाहा हरि ओम वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जदनेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे जदनेन कल्पन्ताम् ओजश्च मे सहश्च मे आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे परोकुङ्खि च मे शरीराणि च मे आयुश्च मे जरा च मे जदनेन कल्पन्ताम् ज्येष्ठञ्च मे आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वरखिमा च मे द्राघिमा च मे वृद्धञ्च मे वृद्धिश्च मे जदनेन कल्पन्ताम् सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे विश्वञ्च मे महश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिख्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे जदनेन कल्पन्ताम् ऋतञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्तञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुखा च मे सुदिनञ्च मे जदनेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे शीरञ्च मे लयश्च मे जदनेन कल्पन्ताम् सञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भगश्च मे द्रविणं च मे भद्रञ्च मे श्रेयश्च मे वसीयश्च मे यशश्च मे जदनेन कल्पन्ताम् ऊर्क च मे सूनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुश्च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च मे औद्भिद्यञ्च मे जदनेन कल्पन्ताम् ग्रहिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे छितञ्च मे नञ्च मे छुच्च मे जदनेन कल्पन्ताम् वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुपथ्यञ्च मे रिद्धञ्च मे रिद्धिश्च मे किप्तञ्च मे किप्तिश्च मे मतिश्च मे सुमतिश्च मे जदनेन कल्पन्ताम् व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुदगाश्च मे खल्वाश्च मे प्रियङ्गवश्च वेणवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जदनेन कल्पन्ताम् अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे शीसञ्च मे क्रपुच मे जदनेन कल्पन्ताम् अग्निश्च मे आपश्च मे विरुधश्च मे औषधयश्च मे कृष्टपच्याश्च मे कृष्टपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे जदनेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे एमश्च मे इत्या च मे गतिश्च मे जदनेन कल्पन्ताम् अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूखा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे जदनेन कल्पन्ताम् मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जदनेन कल्पन्ताम् पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे समा च मे इन्द्रश्च मे नक्षत्राणि च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे जदनेन कल्पन्ताम् अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च मे उपागुंसुश्च मे अन्तर्जामश्च मे ऐन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जदनेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे इन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाक्नीवतश्च मे हारियोजनश्च मे जदनेन कल्पन्ताम् श्रुचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्राव
रावाणश्च मे दिग्वणे च मे पूतभृच्च मे आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे बभृतश्च मे स्वगाकारश्च मे जदनेन कल्पन्ताम् अग्निश्च मेर्घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे गुलयः सक्करयोदिशश्च मे जदनेन कल्पन्ताम् वृतञ्च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे उर्वष्टिबे बृहद्रथन्तरे च मे जदनेन कल्पन्ताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पंचविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे जदनेन कल्पन्ताम् चतस्रश्च मे टौश्च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे खत्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जदनेन कल्पन्ताम् त्र्यविश्च मे द्वितीयवाच्च मे द्वितीयोहि च मे पंचाविश्च मे त्रिवशश्च मे तुर्जवाच्च मे तुर्जोहि च मे जदनेन कल्पन्ताम् पष्टवाच्च मे पष्टोहि च मोक्षा च मे वसा च ऋखभश्च मे बेहश्च मे नडवाश्च मे धेनुश्च मे जदनेन कल्पन्ताम् वाजाय स्वाहा प्रशवाय स्वाहा पिजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा हरपतये स्वाहा हे मुग्धाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा विनगुंसिन आन्त्यायनाय स्वाहा अन्त्याय भौवनाय स्वाहा भुवनस्य पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा इयन्ते राण्मित्रा यजन्ता सिजमन ऊर्जे त्वा वृष्टे त्वां प्रजानां त्वाधिपत्याय आयुर्जज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां गुंश्रोत्रं यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनोयज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां ब्रह्मा यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां गुंस्वर्यज्ञेन कल्पतां पृष्ठं यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां स्तोमश्च जजुश्च ऋक्च साम च बृहच्च रथन्तरञ्च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूमवेट् स्वाहा। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहम जानि गर्भधमा त्वं जासि गर्भधम् गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सछन्दाः सूचिभिः सम्यन्तु त्वा सह स्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदृश्य धीरा अन्वालेभिरेरथयो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवन्तदुसुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखान् ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदधे कुधीराः जदपूर्वं यक्ष्यमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजो गुंखि यस्मिन् प्रतिष्ठिता रथनाभा विवाराः
यस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वा निवजन्मनुख्याने नीयते भीषुभ्रिवार्जिन इव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशेरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्य सानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्ञायाश्च पुरुषः पादोष्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध उदैत्पुरुषः पादोषेहा भवत्पुनः ततो बिभुवं व्यक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचोभयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुषं व्यदधुः कतिधाभ्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शिष्णोर्द्यौः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तो स्यासीदाज्यं ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानान् अवध्नन् पुरुषं पशुम् जदनेन जदनमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्या पहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनौ व्यात्तम् इष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण हरिः ॐ आसुः सिसानो प्रखभो न भीमो घनाघनः शोभणस्य रेखणीनां संक्रन्दनो निमिष एकवीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेना निमिषेण जिष्णुना जुत्कारेण दुश्चवनेन धिष्णुना तदिन्द्रेण जयत तसहध्वं युधो नर इखुहस्तेन वृष्णा स इखुहस्तैः सनिखङ्गिभिर्वशीस गुंसृष्टा सयुध इन्द्रो गणेन्न स गुंसृष्टजित्सोमपा बाहु सर्द्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथे न रक्षोहामित्रा अपबाधमानः प्रभञ्जत्सेनाः प्रमीळो युधा जयन्नस्माकमेद्य वितारथा नाम बलविज्ञायस्थवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित
गोत्रभिदङ्गो विदं वज्रबाहुञ्जयन्तमज्मप्रमिणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुंरवध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुष्यवनः प्रतनाखाड्ययुध्यो अस्माकगुंसेना अवतु प्रियोत्सो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुंसर्धौग्रह्म महामनशाम्भुवनच्यवानां घोघो देवानां जयतामुदस्थात् उद्धरेखयमघवन्नायुधानुसत्त्वनां मामकानां मनागुंसे उद्वृत्तहन्वाजिनान् वाजिनान्युद्रथानां जयतां जन्तुभोखाः अस्माकमिन्द्रः समृते खुध्वजे स्वस्माकं जा इखवस्ता जयन्तो अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाज्ञानप्वे परेहि अभिप्रेहि निर्दह हृत्सु शोकेरन्धेनामित्रास्तमसा सचन्ताम् अवसृष्टा परापत सर्वे ब्रह्म सगुंसिते गच्छान् मित्रान् प्रपद्य स्वमामीखा खञ्चनोचिखः प्रेता जयता नर इन्द्रो वः सर्म गच्छतु उग्रावः सन्तु बाहवो नाधृष्या जथा सथ असौजा सेना मरुतः परेषामभ्येतिन ओजसा स्पर्धमाना ताङ्गुहत तमसा पवृतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म गच्छतु विश्वाः शर्म गच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वा नुदेवा मदन्तो हरिः ॐ बिभ्राट् बृहत् पिबतु सौम्यं मध्वायुर्ददज्ञपता वविहृतं वातजूतो जो अभिरक्षतित्मना प्रजाः पुपोखपुरुधा विराजति उद्युत्तञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकक्षसा भुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि देव्या वध्वर्जु आगतगुंरथेन सूर्यत्वचा मध्वा जज्ञगुं समञ्जाथे तं प्रज्ञथा यं वेनश्चित्रं देवानां तं प्रज्ञथा पूर्वथा विश्वथे मथा ज्येष्ठता तिम्बरिः खदगुं स्वर्विदम् प्रतीचीनं व्रजनन्दोहसे धुनिमासुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत्कृष्णीगर्भा ज्योतिर्जरायुरजसो विमाने इममपागुं सङ्गमे सूर्यस्य शिशुन्न विप्रा मतिभीरिहन्ति चित्रं देवानाम् उदगादनीकञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्तुखश्च आन इडाभिर्विदथे कुसुषस्ति विश्वानरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिपित्वे मनीखा जदद्दकच्चवृत्तहन्नुदगा अभिसूर्य सर्वन्तदिन्द्रते वसे तरणिरुष्यदरे सतो ज्योतिष्कृतसि सूर्य विश्वमाभासिरोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं सञ्जभार यद्देदयुक्तहरितः सदस्थादाद्रात्रिवा सस्तनुते सिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुतेद्यो रूपस्थे अनन्तमन्यद्रुसदस्य पाजः कृष्णमन्यद्धरितः संभरन्ति बडमहा असि सूर्यबडादित्यमहा असि महस्ते सतो महिमापनस्य ते धादेव महा असि वट्सूर्यसर्वसा महा असि सत्रादेव महा असि मनहा देवा नाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम् अद्या देवा उदिता सूर्यस्य निरगुंहसः पिप्रीता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौहौ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतन्मर्तञ्च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्य
पश्यन् हरिः ॐ मा ॐ भूः ॐ भुवः ॐ स्वः ॐ मा नमस्ते रुद्रमन्यवौतोतैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्त हस्ते बिभर्षस्तवे शिवाङ्गिरितृतां कुरु माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुंसुमनासत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिखक अहिश्च सर्वाञ्जम्भयः सर्वाश्च जातु धान्योद्धराचीः पराशुव असौजस्ताम्रो वरुण उत बभ्रोः सुमङ्गलः ये चैनगुं रुद्रा अवितो दिक्षु श्रिताः सहस्रशो वैखा गुंहेड ईमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्न्योर्जाम् जास्यते हस्तैखवः पराता भगवो वप विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हे त्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् मृणुक्तु विश्वतः अथौज इखुधिस्तवारे अस्मन्निधेहि तम् अवतत्य धनुष्ट्वगुं सहस्राक्षसते खुदे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्तयायुधाया नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मानौक्ष्यन्तमुत मानौक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकेतनये मानयायुखि मानो गोखुमानो अस्वे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्ह विखमन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विखीमथे पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बबलुसाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्रायाततायिने क्षेत्राणां पतये नमो नमः सूताया हन्त्यै वनानां पतये नमो नमो रोहितायस्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवष्कृतायोखधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोखाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निखङ्गिण इकुधिमते तस्कराणां पतये नमो नमः श्रिकायभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आव्याधिनीभ्यो विविदन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो ग्रत्सेभ्यो ग्रत्सपतिभ्यश्च वो नमो नमो
विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानीभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीदुष्टमाय चेखुमते च नमो हृष्वाय च वामनाय च नमो बृहते च परखीयसे च नमो वृद्ध्याय च सवृधे च नमो ज्ञाय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्र्याय च सीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भ्याय च नमो जगन्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः ऊर्वर्जाय च खल्याय च नमो वन्याय च कक्षाय च नमः सर्वाय च प्रतिसर्वाय च नमः आसुखेणाय च सुरथाय च नमः सूराय च वभेदिने च नमो विल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुधिमते च नमस्तीक्ष्णे सवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो विघ्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पारजाय च वारजाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः सस्फ्याय च फेन्याय च नमः सिकत्याय च प्रभाजाय च नमः किगुंसिलाय च क्षणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेख्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुष्क्याय च हरित्याय च नमः पागुंसभ्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरुमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमः ईखुकृद्भ्यो धनुष्कृद्भ्यश्च वो नमो नमो वह किरिकेभ्यो देवानांगुहृदयेभ्यो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिर्हतेभ्यः द्रापेयन्दसस्पदे दरिद्रनीललोहित आसां प्रजानां येषां पशूनां मा भेर्माङ्रोन्मोचनः किञ्चनाममत इमा रुद्राय तवशे कपर्दिने क्षयद्वीराय प्रभरामहे मतिः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवातनुः शिवा विश्वाहा भेखजी शिवारुतस्य भेखजी तया नो मृडजीवसे परिनो रुद्रस्य हेतिर्वृणुक्तु परितेखस्य दुर्मतिरघायोः अवस्थिरामगवद्भ्यस्तनुखवीडवस्तोकायतन याय मृड वीदुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयो न्यवस्मिन्निवपन्तु ताः सहस्राणि सहस्रो बाह्वोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असंख्याता सहस्राणि जे रुद्रा अधिभूम्यां
तेखागुं सहस्रजोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवा अधि तेखागुं सहस्रजोजने वधन्वानि तन्मसि नीलग्रीवाः सितिकण्ठा दिवगुं रुद्रा उपसृताः तेखागुं सहस्रजोजने वधन्वानि तन्मसि नीलग्रीवाः सितिकण्ठाः सर्वा अधः क्षमाचराः तेखागुं सहस्रजोजने वधन्वानि तन्मसि ये वृक्षे कुसस्पिञ्जरा नीलग्रीवा विलोहिताः तेखागुं सहस्रजोजने वधन्वानि तन्मसि ये भूतानामधिपतयो विशिखासः कपर्दिनः तेखागुं सहस्रजोजने वधन्वानि तन्मसि ये पथां पथि रक्षय ऐलवृदा आयुर्धः तेखागुं सहस्रजोजने वधन्वानि तन्मसि ये तीर्थानि प्रचरन्ति स्रकाहस्तानि खङ्गिणः तेखागुं सहस्रजोजने वधन्वानि तन्मसि येन्नेखु विदन्ति पात्रेखु पिबतो जनान्न तेखागुं सहस्रजोजने वधन्वानि तन्मसि जयेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेखागुं सहस्रजोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिविजेखाम्बरखमिखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिक्मोजश्च नो द्वेष्टितमे खाञ्जम्बे दध्मः नमोऽस्तु रुद्रेभ्यो जे अंतरिक्षे जे खां वातैखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिक्मोजश्च नो द्वेष्टितमे खाञ्जम्बे दध्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे खामन्नमिखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिक्मोजश्च नो द्वेष्टितमे खाञ्जम्बे दध्मः ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ वयगुं सोमव्रते तव मनस्तनोखु बिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्रस्राम्बिकया तञ्जुखस्व स्वाहैखते रुद्रभागयाखुस्ते पशुः अवरुद्रमदीमजवदेवं त्र्यम्बकं यथा नो वस्य संस्करद्यथानः श्रेयसस्करद्यथानो व्यवसाययात् भेखजमसि भेखजङ्गवे स्वाय पुरुखाय भेखजम् सुखं मेखाय मेष्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूजवतोतिः अवतत धन्वापि नाकावसः कृत्तिवासा अहिगुंसन्नः शिवोतिः त्रायुखं जमदग्नेः कश्यपस्य त्रायुखम् यद्देवे खुत्र्यायुखं तन्नो अस्तु त्रायुखम् शिवो नामासि स्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ॐ उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सासहुवाश्चाभ्युगुवाच विक्षिपः स्वाहा अग्निगुं हृदये नासनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जक्ना सर्वमतश्नाभ्यामीशानमन्युना महादेवमन्तः परसव्येनोग्रं देवं वनिष्ठुना वसिष्ठहनुः सिंगीनिकोस्याभ्याम् उग्रं लोहितेन मित्रगुं सौर्वृत्तेन रुद्रं दौर्वृत्तेनेन्द्रं पक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठगुं रुद्रस्यान्तः पार्श्व्यमहादेवस्य जत्किच्छर्वस्य वनुष्ठुः पशुपतेः पुरी तत लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्थभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा
तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निष्कृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्याङ्गुं स्वाहा हरि ओम वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जदनेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे जदनेन कल्पन्ताम् ओजश्च मे सहश्च मे आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे परोकुङ्खि च मे शरीराणि च मे आयुश्च मे जरा च मे जदनेन कल्पन्ताम् ज्येष्ठञ्च मे आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वरखिमा च मे द्राघिमा च मे वृद्धञ्च मे वृद्धिश्च मे जदनेन कल्पन्ताम् सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे विश्वञ्च मे महश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिख्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे जदनेन कल्पन्ताम् ऋतञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्तञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुखा च मे सुदिनञ्च मे जदनेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे शीरञ्च मे लयश्च मे जदनेन कल्पन्ताम् सञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे यशश्च मे जदनेन कल्पन्ताम् ऊर्क च मे सूनृता च मे पयश्च मे रसश्च मे घृतं च मे मधुश्च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मे औद्भिद्यं च मे जदनेन कल्पन्ताम् रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे छितं च मे नं च मे छुच्च मे जदनेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथ्यं च मे रिद्धं च मे रिद्धिश्च मे कृप्तं च मे कृप्तिश्च मे मतिश्च मे सुमतिश्च मे जदनेन कल्पन्ताम् व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुदगाश्च मे खल्वाश्च मे प्रियङ्गवश्च वेणवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जदनेन कल्पन्ताम् अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे शीशं च मे त्रपु च मे जदनेन कल्पन्ताम् अग्निश्च मे आपश्च मे विरुधश्च मे औषधयश्च मे कृष्टपच्याश्च मे कृष्टपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जदनेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे एमश्च मे इत्या च मे गतिश्च मे जदनेन कल्पन्ताम् अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूखा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे जदनेन कल्पन्ताम् मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जदनेन कल्पन्ताम् पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे समा च मे इन्द्रश्च मे नक्षत्राणि च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे जदनेन कल्पन्ताम् अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च मे उपागुंसुश्च मे अन्तर्जामश्च मे ऐन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जदनेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे
महेन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाक्नीवतश्च मे हारियोजनश्च मे जदनेन कल्पन्ताम् श्रुचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिग्वणे च मे पूतभृच्च मे आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे बभृतश्च मे स्वगाकारश्च मे जदनेन कल्पन्ताम् अग्निश्च मेर्घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे गुलयः सक्करयोदिशश्च मे जदनेन कल्पन्ताम् वृतञ्च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे उर्वष्टिबे बृहद्रथन्तरे च मे जदनेन कल्पन्ताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे जदनेन कल्पन्ताम् चतस्रश्च मे टौश्च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे खत्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जदनेन कल्पन्ताम् त्र्यविश्च मे द्वितीयवाच्च मे द्वितीयोहि च मे पञ्चाविश्च मे त्रिवशश्च मे तुर्जवाच्च मे तुर्जोहि च मे जदनेन कल्पन्ताम् पष्टवाच्च मे पष्टोहि च मोक्षा च मे वसा च मे ऋखभश्च मे बेहश्च मे नड्वाश्च मे धेनुश्च मे जदनेन कल्पन्ताम् वाजाय स्वाहा प्रशवाय स्वाहा पिजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा हरपतये स्वाहा हेमुग्धाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा विनगुंसिन आन्त्यायनाय स्वाहा अन्त्याय भौवनाय स्वाहा भुवनस्य पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा इयन्तेराण्मित्रा यजन्ता सिजमन ऊर्जे त्वा वृष्टे त्वां प्रजानां त्वाधिपत्याय आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां गुंश्रोत्रं यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनोयज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां ब्रह्मा यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां गुंस्वर्यज्ञेन कल्पतां पृष्ठं यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां स्तोमश्च जजुश्च ऋक्च साम च बृहच्च रथन्तरञ्च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम वेट् स्वाहा।